श्री निर्गुण दर्शन रूपे महारुद्रा वज्र हनुमान मारुति मारुतीनारे अंजनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठ वि बले सौख्यकाले शोकहर्ता धूत वैष्णव गायका दीनानाथा हरिरूपा सुन्दरा जगदंतरा पाताल देवता हन्ता लेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुरे कालाग्नि कारा वेखता कापति भये ब्रह्माण्डे मायिली नेणो आवळे दन्तपङ्की नेत्राग्निलिल्या ज्वाला भ्रुपुटी तालिल्या भये कुच्छने मुरडिले माथा किरपी कुंदले भरी सुवर्णकटिका सोटी ठण्डा किंकेनी लाङ्गदा पर्वता ऐसा नेतका सरमातऊ चपळाङ्ग पाहता मोठी महाविद्युल्लते परि कोटि चा कोटि उड्डाणे जे पावे उत्तरे कडे मन्दाी सारिखा द्रोणु क्रोधे उत्पाटिला नेला आला गेला मनोगति मनासे टाकिले मागे गतीसी सी नसे अनुपासोनि ब्रह्माण्डा ए होत मोत जातसे तया सी तुळणा मोठे मेरु मन्दारधा ब्रह्माण्डा भोगते वेढे भज्रपुच्छ तया से पूरणा कैशि ब्रह्माण्डे पाहता न से आरक्तदे भेदिले धन धनधान्य पशुवृद्धि पुत्रपौत्र समस्त हि पावती रूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेत सम्बन्धादि रोग व्याधि समस्त हि नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले बले दृढदेवो निस्सन्देहो संख्याचन्द्रकला गुणे रामदासे अग्रवर्णु कपिकुलासिमण्डणू रामरूपे अन्तरात्मा दर्शने दोषनासते नासति भीमरूपे महारुद्रा वज्रहनुमान मारुते नारे अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठविकारे शोकहर्ता दूत वैष्णव गायका दीनानाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे ऊचलि बाहो आवेशे लोटला पुडे कालाग्नि कालरुद्राग्निखता कापति भये ब्रह्माण्डे मायिली नेणु आवळे दन्तपङ्कति ज्वाळा भ्रुकुटी ताटिल्या बळे पुच्छले मुरडिले माथा किरीडि कुण्डले वरी सोटी सोटिघण्टा किं ठकारे पर्वता ऐसा नेतका सलपातरु चपलाङ्गपाहता मोठे महाविद्युल्लते परि कोटि च कोटि उड्डाणे जे पावे उत्तरे कडे मन्दात्रे सारिखा खाद्रोणो क्रोधे उत्पाटीला बळे हानिला मागुटीनेला आला गेला मनोगति मनासे टाकिले मागे गतीसी तुलनानसे अनुपातोनि ब्रह्मांडा एवढा होत जात असे तयासी तोरणा कोठे मेरुमندان धाकुटे ब्रह्मांडा भोवते वेळे वज्रपुच्छे करुशके या से पूर्णा कैचि ब्रह्माण्डे पाहता न से आरक्तदे डोळाग्रासिले सूर्यमण्डला वाडता बाढका बाधे भेदिले सूर्यमण्डला धनधान्य धान्य पशुवृद्धि पुत्रपौत्र समस्त हि पावती रूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेतसम्बन्धादिरोगव्याधि समस्त हि नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धराश्लोके लाभे शो भले बलि दृढदेवो निस्सन्देवो चन्द्रकला गुणे रामदासे अग्रवर्णु कपिकुलासिमण्डणू रामरूपे अन्तरात्मा दर्शने दोष ीमरूपे महारुद्रा मारुति वनारे अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूत वैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता सिन्दूरलेपना लोकनाथ जगन्नाथ प्राणनाथ पुरातना पुण्यवंता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचलि बाहो आवेशे लोटला पुरे कालाग्नि कारा देखता कापति भये ब्रह्माण्डे मालि नेणो आवळे दन्तपङ्कली नेत्राग्निलिल्या ज्वाळा भ्रुकुटी ताटिल्या वळे उच्छते मुर्डिले माथा किरिधी कुंदले वरी। सुवर्ण कटिका सोटी घंडा किंकिनिलांगला। ठकारे पर्वता ऐसा तका सरपातलू। जबलांग पाहता मोठे महाविद्युल्लते परी। कोटिचा कोटि उड्डाणे जे पावे उत्तरे कडे। मन्दाी सारिखा द्रोणु क्रोधे उत्पाटिला बाला मनोगति मनासि टाकिले मागे गति सी तु अनुपासोनि ब्रह्माण्डा एत जातसे तया सी तुळणा गोठे मेरु मन्दारधा ब्रह्माण्डा भोगते वेढे भज्रपुच्छ तया से पूर्णा कैचि ब्रह्माण्डे पाहता न आरक्त देखिले डोला ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्र पौत्र समस्त हि रूप विद्यादि स्तोत्र पाठे करोनिया भूतप्रेत सम्बन्धादि रोगव्याधि समस्त हि नासति दूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले बले दृढदेवो निस्सन्देहो गुणे रामदासे अग्रकर्णु कपिकुलासिमण्डणु रामरूपी अन्तरात्मा दर्शने दोष नासति इति श्रीरामदासकृतसङ्कटनिरसनं मारुतिस्तोत्रं सम्पूर्णम्